ఇప్పుడే ఎన్గోల్డ్ బయర్స్ కి కాల్ చేయండి. మీ తాకట్టు బంగారం కష్టాలకి గుడ్ బై చెప్పండి. And for सहस्राक्षसहस्रपाद धत्वस्केशानः ततो विश्वं व्यक्रामद सम्भृतं बृहदात्यम् यज्ञात् सर्वहुन्दागो दिजग्निरेतस्मजायत तस्मादशेते ब्राह्मणोऽस्य मुखमासीदन्तरिक्षम् दाहमेतं पुरुषं महान्तम् आदित्यों सहस्रदेरुधं देवं विश्वाक्षुषस्तद्विश्वमुपजीवति स्यात्तनुपमा तस्याः शिखाया मध्ये परमारं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे नो विष्णुः प्रचोदयात् विष्णोर्दकंसियो अस्कभाजरुत्तरगोसरस्थोनां रूपमन्नस्य मयिश्रीश्रयदाय निजदेवीं मातरं श्रियं वासं हिरण्मयीं लक्ष्मीं जातवेदो महावः विश्वप्रिये विश्वसारा अमृतत्वमाजन्भवन्ति सत्य समुद्रपति सावित्री हरो देवी मह्यगी तन्मामवदो अवतु माम् ॐ शान्तिः नमस्ते वायो त्वामेव सहना भवतु आपो जनजथा जनः ऋक्षगो शान्तिर्जौ शान्तिर्दिशः शान्तिरवान्तर दिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरहृदिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामागुः वायुः सन्धानम् अमृतस्य देवधारणो भूयासम् जिह्वा मे मधुमत्तमाम्
देवा यज्ञमतन्वद ग्रीष्म यद्भः शर सम्भृतं वृषराज्यम् अजाजदा प्राणा आदित्यवर्ण शक्रः प्रविद्वान् देवाः आदित्यवर्णं तमसः परस्तात् मरीचीनां परर्वस्तोमु रात्रवुत्तममहर्भवति सर्वस्य And for more videos, Please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. Please like, share, and subscribe to the channel. Congratulations, iDream. subscribe to iDream. Subscribe to iDream. So subscribe to iDream Media. iDream की iDream team अंदर की huge congratulations. Please subscribe iDream Media. Please subscribe to iDream. Subscribe iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ను సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to iDream. Please subscribe to iDream. Please subscribe iDream Media. Please do subscribe to iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.